कमलभूमये नमः कटिं पूजयामि जन्महीनाय नमः जगनं पूजयामि लोकमात्रे नमः स्तनौ पूजयामि विशालवक्षसे नमः वक्षस्थलं पूजयामि ज्ञानविचक्षणाय नमः कंठं पूजयामि स्कन्दप्रपूज्यताय नमः स्कन्धान् पूजयामि घनबाहवे नमः बाहून् पूजयामि पुस्तकधारिण्ये नमः हस्तान् पूजयामि श्रोत्रियबन्धवे नमः श्रोत्रे पूजयामि वेदस्वरूपाय नमः वक्त्रं पूजयामि शुभाचिन्ये नमः नासिकां पूजयामि श्रीसरस्वत्यै नमः शिरः पूजयामि ब्रह्मस्वरूपिण्ये नमः सर्वाङ्गानि पूजयामि श्री महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री महासरस्वती देवतायै नमः सर्वाङ्गानि पूजयामि ఇప్పుడు కుంకుమ తీసుకొని ఈ 3 వేలతోటి ఆ పళ్ళెల్లో పూజ చేస్తూ प्रकाशन्ये नमः सुप्रकाशरूपिण्ये नमः ओं महालक्ष्मी नमः ओं महाकाल्ये नमः ओं महाकन्याय नमः ओं सरस्वत्यै नमः ओं भोगवते नमः ओं महाकोशाय नमः कट्टजन्मधराय नमः ओं अशने नमः ओं सर्ववैचित्र्याय नमः ओं सर्वगोपत्रवासिन्ये नमः किञ्चलक्षणकाराय नमः सर्वलक्ष्मी नमः ओं सदानन्दाय नमः ओं सारविद्याय नमः सदाशिवाय नमः ओं